श्रीगुरुभ्यो नमः। गत अधिवेशने गतकक्ष्यायां यदागमपरिभाषा अनित्या इति उक्तम्। अनित्यत्व ज्ञापकं किम् इत्युक्ते आने मुक् इति सूत्रे मुक् विधानमेव इति उक्तम्। किमर्थं सा अनित्या इति अङ्गीकर्तव्यम् इति पृष्टे द्वितीये इत्यत्र तदानीमेव यण् न भवति, अनिष्टः यण् न भवति इति साधितम्। अन्यदपि उदाहरणम् अस्ति, जहार इति। जहार इति विद्यते किल, तत्र पश्यतु, तत्र हृ धातोः यदा वृद्धिः तदानीं हृ इत्यत्र ऋकारस्य वृद्धौ कृतायाम् आर् इति भवति। तर्हि तत्र द्वित्वादिकं कृतं जहार अ इति। इदानीम् आत औ नलः इति एकं सूत्रं विद्यते। तत्र आकारान्तस्य औत्वं भवति। कुत्र? इदानीं पपौ इत्यादिषु वयं शृणुमः। पपौ आत औ नलः इत्यनेन आकारस्य किं भवति? औत्वं भवति। तेन पपौ दधौ इत्यादि रूपाणि सिद्ध्यन्ति। कश्चन पृच्छति, जहार इत्यत्र रेफविशिष्टः आकारः ज ह आर् इति विद्यते किल, तत्र रेफविशिष्टः आकारः अस्ति। एवञ्च रेफविशिष्टस्य आकारस्य तत्र रेफः पृथक् इति न ग्राह्यम्। अयं रेफः आकारस्य समीपे जातः। इतः पूर्वं कुत्र तत्र प्रणिधारयति इत्यत्र अस्माभिः चर्चितं, तद्वदेव अत्रापि हृ इति ऋकारस्य स्थाने अयम् आकारः आगतः। आकारस्य समीपे रेफः विद्यते इति कारणात् आकारस्य समीपे न, आकारमुद्दिश्य एव रेफः विहितः। तद् अस्माभिः दृष्टम्। उरन्रपरः इति सूत्रेण किमुक्तम्? आकारस्य समीपे रेफः विहितः। एवञ्च यमुद्दिश्य विहितः इत्युक्ते आकारमुद्दिश्य एव रेफः विहितः। एवञ्च दार् इत्यत्र सः रेफः, दार् इत्यत्र दा इत्यस्य अवयवः न भवितुमर्हति, तत् साधु। परन्तु तत्र आ इत्यस्य अयं रेफः अवयवः भवेत् किल, तत्र तद्वद् अत्रापि जहार् इत्यत्र अयं रेफः हा इत्यस्य अवयवः न भवेत्, परन्तु आ इत्यस्य अवयवः भवेत्। एवञ्च अवयवः भवेत्। अतः यदागमपरिभाषा अत्र प्रवर्तेत। यदागमः इति शब्देन अयं रेफः ग्रहीतुं शक्यते। एवञ्च आत औ नलः इत्यत्र आत् इति यदा आकारः गृह्यते, जहार इत्यत्र अयम् आकारः ग्रहीतुं शक्यते। रेफविशिष्टः आकारः ग्रहीतुं शक्यते। एवञ्च रेफविशिष्टस्य आकारस्य स्थाने औत्वं भवितुमर्हति किल इति पृच्छति कश्चन यदागमपरिभाषा सञ्चारेण। तदानीं वदति न सा परिभाषा अनित्या इति अस्माभिः अङ्गीकृतम्। अनित्या इति अङ्गीकारात् एतादृशस्थलेषु सा परिभाषा न प्रवर्तते। कुत्र न प्रवर्तते इत्युक्ते यत्र अस्माकम् इष्टं विद्यते किल, लक्ष्यमेव अस्माकं भगवान् विद्यते। एवञ्च लक्ष्यसिद्धये एव अस्माभिः सर्वं कर्तव्यम्। एवञ्च जहार इत्यत्र औकारविशिष्टं रूपं न इष्टम्, अपि तु हा इति श्रूयमान आकारविशिष्टमेव अस्माकम् इष्टम्। अतः तदर्थम् इयं परिभाषा अनित्या इति अङ्गीक्रियते। एवञ्च जहार इत्यत्र औत्वम् अपि न। जहार इत्यादौ आत औ नलः इति च न। एकः विषयः। अन्यः विषयः, न च आकारादेः वर्णस्य वर्णान्तरम् अवयवः कथम् इति वाच्यं वचनेन अवयवत्वबोधनात्। सामान्यः प्रश्नः, ननु वर्णाः सन्ति किल, वर्णाः सर्वेपि पृथक् पृथक् एव सन्ति। एकस्य वर्णस्य अन्यः वर्णः अवयवः इति वक्तुं न शक्नुमः। पश्यन्तु, इदानीम् एकस्य अन्यः अवयवः इति अयं व्यवहारः कदा प्रचलति इत्युक्ते यदा तावत् उभौ अपि स्तः तदा एव एकस्य अन्यतरः अवयवः इति वक्तुं शक्नुमः। इदानीं मम शरीरम् अपि अस्ति,
मम हस्तः अपि अस्ति अस्मिन् क्षणे अथवा अस्मिन् समये, तदानीमेव मम शरीरस्य मम हस्तः अवयवः इति वक्तुं शक्नुमः। यदा तावत् शरीरम् अस्ति तदा हस्तः नास्ति, यदा हस्तः अस्ति तदा शरीरं नास्ति इति यदि स्यात् तदानीं शरीरस्य हस्तः अवयवः, हस्तः शरीरस्य अवयवः इत्येवं वक्तुं न शक्नुमः। वर्णाः एवमेव सन्ति। किं कारणम् इत्युक्ते वर्णाः क्षणिकाः। यदा एकः वर्णः अस्ति तदानीं द्वितीयः वर्णः नास्ति, यदा द्वितीयः अस्ति तदानीं प्रथमः नास्ति। तर्हि प्रथमस्य द्वितीयः अवयवः अथवा द्वितीयस्य प्रथमः अवयवः इति कथं वा वक्तुं शक्नुमः इति पृच्छति। परन्तु इयं परिभाषा कथं किम् अस्यां परिभाषायां किम् अस्ति इत्युक्ते यदागमाः तद्गुणीभूताः आगमाः, आगमाः नाम वर्णाः एव, वर्णरूपाः एव किल आगमाः। एवञ्च वर्णरूपाः आगमाः कस्यचित् अवयविनः भवेयुः इति अस्ति। कथं वा कस्यचित् अवयवाः भवेयुः इति वदति। कथं वा वर्णाः अवयवाः भवितुम् अर्हन्ति अन्यस्य कस्यचित् इति पृच्छति। न च अकारादेः वर्णस्य, अकारस्य वा भवतु आकारस्य वा भवतु, जहार इत्यत्र आकारः वर्णः, न च आकारादेः वर्णस्य वर्णान्तरम् अवयवः कथम् इति प्रश्नः। न च वाच्यं, एवं न अस्माभिः प्रष्टव्यं। किं कारणम् इत्युक्ते यदि वाक्यमस्ति प्रमाणमस्ति तर्हि सर्वम् अङ्गीकर्तव्यमेव। वाक्यमस्ति, किं वाक्यमस्ति, आद्यन्तौ टकितौ इति आदि अन्तशब्दः प्रयुक्तः, आद्यन्तशब्दौ प्रयुक्तौ। एवञ्च कस्यचित् आद्यवयवः अन्यस्य कस्यचित् अन्तावयवः इति प्रयुक्तमिति कारणात् वचनेन अवयवत्वबोधनात्, एवञ्च वचनमेव अवयवः इति वदति, अतः अस्माभिः अङ्गीकर्तव्यं। ननु वचनं बोधयति इति कारणात् अङ्गीकर्तव्यं वा? पाणिनिः उक्तवान् इति कारणात् सर्वथा अवयवः इति अङ्गीकर्तव्यं वा इत्युक्ते सः वदति अवयवः इत्युक्ते अवयवसदृशः इत्यर्थः। तर्हि आद्यन्तौ टकितौ इत्यत्र टित् आद्यवयवः भवति इत्युक्ते आद्यवयवसदृशः भवति। खित् उद्देश्यस्य अन्तावयवः भवति इति उक्ते अन्तावयवसदृशः भवति इत्यर्थः। एवं रीत्या तत्र तस्य च अवयवत्वसादृश्ये पर्यवसानं बोध्यम्। समाप्तम्। न च उक्तज्ञापकात् वर्णग्रहणे अस्याः अप्रवृत्तिः इति वाच्यम्। आनेमुक् इति सूत्रे भाष्ये अकारस्य अङ्गावयवस्य मुक् इत्यर्थे पचमानः इत्यत्र तास्यनुदात्तेति स्वरः न स्यात् इति आशङ्क्य अदुपदेशभक्तः तद्ग्रहणेन गृहीष्यति इत्युक्तेः असङ्गत्यापत्तेः। इदानीम् इयं परिभाषा अनित्या इति अस्माभिः साधितं। यदागमपरिभाषा अनित्या इति। अनित्या इत्यत्र किं ज्ञापकम् इत्युक्ते आनेमुक् इत्यत्र मुग्विधानमेव ज्ञापकम्। आनेमुक् इत्यत्र मुग्विधानं कथं ज्ञापकम् इति किञ्चित् कस्मिन् सन्दर्भे मुग्विधानं ज्ञापकम् इति चिन्तयन्तु। पच् आ आन इति अवस्था, तत्र वस्तुतः अकस्सवर्णे दीर्घः इति दीर्घः प्राप्तः। दीर्घः कीदृशः इत्युक्ते वर्णकार्यं। दीर्घः वर्णकार्यं, वर्णयोः कार्यमेव किल वर्णकार्यम्। एवञ्च दीर्घरूपं वर्णकार्यं प्राप्तं। वर्णकार्ये प्राप्ते सति पाणिनिः आनेमुक् इति मुखं करोति। एवञ्च मुक्करण अनन्तरं मुक् प्रवृत्ति अनन्तरं मुग्विशिष्टस्य अम् इत्यस्य यदागमपरिभाषया अक्त्वेन ग्रहणं कृत्वा यदि सवर्णदीर्घं वयं कुर्मः तर्हि पचान इति रूपं सिद्ध्यति। स च सवर्णदीर्घः पूर्वमेव प्राप्तः। एवञ्च यदि सवर्णदीर्घः एव इष्टः तर्हि मुग्विधानं व्यर्थं। मुग्विधानं व्यर्थं सत् किं ज्ञापयति, यदागमपरिभाषा न प्रवर्तते इति। तर्हि यदि यदागमपरिभाषा तत्र न प्रवर्तते तर्हि किं भवति, वर्णकार्यं तावत् न भवति। एवञ्च वर्णकार्ये यत्र यत्र वर्णकार्यं कर्तव्यम्, अत्र प्रकृते कीदृशं वर्णकार्यम्, अकस्सवर्णे दीर्घः इति सवर्णदीर्घरूपवर्णकार्यं कर्तव्यं। यदि वर्णकार्यं क्रियते तर्हि मुग्विधानं व्यर्थं स्यात्। मुग्विधानं व्यर्थं सत् किं ज्ञापयति, वर्णकार्ये कर्तव्ये एव इयं परिभाषा अनित्या।
इति ज्ञापयति। अतः वर्णकार्ये एव इयं परिभाषा अनित्या, अन्यत्र सर्वत्र इयं परिभाषा नित्या एव। इत्युक्ते यदागमपरिभाषा वर्णकार्यविषया एव। यदागमपरिभाषया यदा वा किञ्चित् यदागमपरिभाषा कुत्र प्रवर्तते, वर्णविषये एव प्रवर्तते। यदागमपरिभाषा कुत्र न प्रवर्तते, वर्णविषये एव न प्रवर्तते कुत्रचित्। एवञ्च नित्यत्वम् अनित्यत्वम् इत्येतदुभयं कुत्र, वर्णविषये एव इति वक्तुं शक्यते वा इति कश्चन पृच्छति, कस्यचित् आशङ्का। उक्तज्ञापकात् वर्णग्रहणे अस्याः अप्रवृत्तिः इति न च वाच्यं, तथा न वाच्यम्। आने किं कारणम्, आनेमुक् इति सूत्रे भाष्यप्रयोगः एव तत्र ज्ञापकं। कुत्र इत्युक्ते वर्णविषये एव इयं परिभाषा इति कथनम् असाधु इत्यत्र भाष्यविचारः एव प्रमाणम्। किम् इत्युक्ते स्वरविषये अस्याः परिभाषायाः प्रवृत्तिः भाष्यकारैः साधिता। यदि त्वया वर्णविषये एव इयं परिभाषा इति उच्येत तर्हि स्वरविषये इयं परिभाषा प्रवर्तते इति भाष्यकारस्य कथनम् असङ्गतं स्यात्। भाष्यकारः यतः तथा कथयति तेन किं ज्ञायते, वर्णविषये वर्णभिन्नविषये इति तत्र सर्वविषयिनी एव इयं परिभाषा इति स्वीकर्तव्यम्। आनेमुक् इति सूत्रे भाष्यं किमस्ति, आनेमुक् इति सूत्रे भाष्ये अकारस्य अङ्गावयवस्य मुक् इत्यर्थे, अंगावयवस्य अकारस्य मुक् इति कस्य अर्थः, आनेमुक् इति सूत्रस्य अर्थः अंग अवयवस्य अकारस्य मुक्। एवं आनेमुक् सूत्रस्य अर्थः वर्णितः। अंगं नाम किं, पच् शप् पच् अ आन। इदानीं पच् अ इत्यस्य अंगम् इति नाम, यस्मात् प्रत्ययविधि तदादि प्रत्ययेऽङ्गम्। अतः प्रत्ययः आन इति प्रत्यये परे, तदादि इत्युक्ते पच् इत्येतदादि पच इति इदं स्वरूपम् अंगम् अंगसंज्ञकं भवति। अंगावयवस्य अंग अवयवस्य अकारस्य, अंगावयव अकारः कः, पच इत्यत्र अन्ते श्रूयमानः अकारः। अंगावयवस्य अकारस्य अंगावयवस्य मुक् तस्य मुगागमः इत्यर्थे पचमानः इत्यत्र सूत्रे भाष्ये किम् आशङ्कितं, तासि अनुदात्तेत् इति स्वरः न स्यात्, तास्य अनुदात्तेत् इति स्वरः न स्यात् इति विचारं कृत्वा अदुपदेशभक्तः तद्ग्रहणेन गृहीष्यते। अदुपदेशभक्तः येन तत्रैव स्वरकार्ये पचमानः इत्यत्र एव स्वरविषये इयं परिभाषा प्रवर्तते इति उक्तम्। इति स्वरः न स्यात् इत्याशङ्क्य अदुपदेशभक्तः, ह्रस्व अकार उपदेशः तस्य भक्तः तेन गृहीतः लाक्षणिकः अयं, तद्ग्रहणेन ह्रस्व अकारग्रहणेन गृहीष्यते इत्युक्तेः। तथा उक्तत्वात् असङ्गत्यापत्तिः, असङ्गतं स्यात् तद्वचनं। किं वचनं, वर्णविषये एव इयं परिभाषा प्रवर्तते अथवा न प्रवर्तते इत्यङ्गीकारे स्वरविषये इयं परिभाषा न प्रवर्तते इति स्यात्। परन्तु स्वरविषये प्रवर्तते इति भाष्यकारः उक्तं, भाष्यकारैः उक्तं, तद् असाधु स्यात्। अतः तथा न अङ्गीकर्तव्यम्। अन्यः विषयः, किञ्च ङमन्तपदावयवस्य ह्रस्वात् परस्य ङमः ङमुड् इत्यर्थे कुर्वन्नास्ते इत्यादौ ङमः ङमुडागमे नत्वप्राप्तिम् आशङ्क्य यदागमाः इति न्यायेन आद्यस्यापि पदान्तग्रहणेन ग्रहणात् पदान्तस्य इति निषेधः इत्यनया परिभाषया आगमानाम् आगमि धर्मवैशिष्ट्यमिपि बोध्यते इत्याशयक ङमुट्सूत्रस्थभाष्य असङ्गतेः। ङमुट्सूत्रम् इत्युक्ते ङमः ह्रस्वात् अचि ङमुट् नित्यम् इति सूत्रम्। ह्रस्वात् अचः, ह्रस्वात् अचः परः यः ङम्, तस्मात् परत्र अचि परे ङमुडागमः स्यात् इति सूत्रस्य अर्थः। ङमः ह्रस्वात् अचि ङमुट् नित्यम् इति अस्ति। तस्य सूत्रस्य तावत् द्वेधा अर्थवर्णनं क्रियते। अत्र तावत् यथा अर्थवर्णनं कृतं तदाश्रित्य अहं वदामि। ङमन्तपदावयवस्य ह्रस्वात् परस्य ङमः ङमुट् इत्यर्थे वस्तुतः कुर्वन् आस्ते इति उदाहरणं। लक्ष्ये प्रथमं ह्रस्वः अच् स्यात्, कुर्व वकारोत्तराकारः ह्रस्वः, तस्मात् परत्र कः स्यात्, ङम् स्यात्,
कुर्वन् नकारः ङम् आस्ते इत्यत्र अच् ङमो ह्रस्वात् अचि ङमुट् ङमुट् नित्यम् इति अस्ति तत्र अस्माभिः किं कृतम् एवं सूत्रार्थः एवमस्ति ङमन्तपदावयवस्य कुर्वन् इति कथम् अस्ति ङमन्तं पदं विद्यते ङमन्तपद अवयवः कः ङम् इत्युक्ते ङमन्तपदम् इति उक्ते सम्पूर्णं पदं ग्राह्यं कुर्वन् इति तस्य अवयवः ङम् इत्युक्ते केवलं कुर्वन् नकारः एव ग्राह्यः सः कथमस्ति ह्रस्वात् परः स्यात् कुर्व इत्यत्र ह्रस्वात् परः स्यात् तस्य ङमुडागमः तस्य किं भवति ङमुडागमः भवति इति अस्मिन् पक्षे तर्हि ङमुट् इति आगमे ङमुट् इति विधेये त्रयः आगमाः सन्ति ङुट् नुट् नुट् इति त्रयः ङुट् इति कवर्गपञ्चमः ङुट् नुट् इति टवर्गपञ्चमः नुट् इति तावत् तवर्गपञ्चमः तर्हि प्रकृते कुर्वन् इति तवर्गपञ्चमः अस्ति इति कारणात् तवर्गः एव गृह्यते नुट् इति तर्हि कुर्वन् आस्ते इत्यत्र तस्य नकारस्य नुट् आगमः ङमुडागमः भवति तर्हि कुर्वन् नुट् आस्ते नुट् इत्यत्र नुट् इति विद्यते किल तद्वक्तव्यं नुट् इति विद्यते किल सः टित् अतः किं भवति कुर्वन् इत्यत्र नकारः अन्त्यः तस्मात् पूर्वत्र भवति तर्हि एवं वक्तव्यं कुर्व नुट् न तत्र बोधार्थम् अहं विविच्य एवं वदामि कुर्व नुट् न आस्ते इति भवति नुट् इत्यत्र टकारः लुप्यते नु इति उकारोपि लुप्यते न इति अवशिष्यते तर्हि कुर्व न आस्ते कुर्व न आस्ते अत्र अस्माभिः चिन्तनीयं प्रथमः नकारः आगमः अन्तिमः नकारः तावत् आगमी इत्युक्ते उद्देश्यभूतः इत्येवम् अस्माभिः स्मर्तव्यं कुर्वन् आस्ते इत्यादौ ङमः ङमुडागमे ङमः ङमुडागमः कृतः नत्वप्राप्तिम् आशङ्क्य तदानीं नत्वं भवति इति काचन आशंका कथं पश्यतु कुर्वन् इदानीं पृथक् चिन्तयतु कुर्वन् इति पृथक् एकं पदम् अस्ति तदानीं रसाभ्यां नोण समानपदे इति सूत्रेण अन्त्यस्य नकारस्य मूर्धन्यः नकारः भवति वा इति प्रश्ने तदानीं किम् उक्तं पदान्तस्य इति निषेधः यदि तावत् दन्त्यनकारः पदान्तः स्यात् तर्हि तस्य नत्वं मूर्धन्यः न भवति इति निषेधः एवञ्च कुर्वन् इति दन्त्यनकारः एव श्रूयते तत् साधु इदानीं कुर्वन् आस्ते इत्यत्र कुर्व नुट् न आस्ते इत्येव अस्माभिः दृष्टम् एवञ्च प्रथमः नकारः तावत् आगमः अन्तिमः तावत् आगमः नास्ति सः वास्तविकः आगमी स एव पदान्तः कुर्व न इत्यत्र द्वितीयः एव पदान्तः प्रथमः पदान्तः नास्ति इदानीं कुर्वन् इति प्रथमस्य नकारस्य रसाभ्यां नोणः इति नत्वं भवतु नाम पदान्तस्य इति निषेधः तस्य न भवति किं कारणं सः पदान्तः नास्ति अतः कुर्वन् नास्ते इति प्रयोगे प्रथमनकारः मूर्धन्यः द्वितीयनकारः यथावत् दन्त्यः एव श्रूयेत इति कश्चन आशङ्कते नत्वप्राप्तिम् आशङ्क्य परन्तु अस्माकं किम् इष्टं तत्र कुर्वन् नास्ते इति नकारद्वये विशिष्टमेव रूपमिष्टम् अतः यदागमपरिभाषायाः सञ्चारं करोति यदागमपरिभाषायां किं यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति उक्तं किल पदान्तस्य इति सूत्रं विद्यते तत्र पदान्तशब्दः प्रयुक्तः पदान्तशब्देन कः गृह्यते कुर्वन् कुर्व न इत्यत्र अन्तिमः नकारः गृह्यते एवञ्च पदान्तशब्देन अयं नकारः गृह्यते किल अन्तिमः नकारः तस्य नकारस्य अवयवः एव पूर्वः नकारः प्रथमः नकारः एवञ्च प्रथमनकारः द्वितीयस्य नकारस्य अवयवः इति कारणात् तद्ग्रहणेन यदा तावत् द्वितीयः नकारः पदान्तस्य इति सूत्रे पदान्तशब्देन गृह्यते तदानीम् अयं प्रथमोऽपि नकारः ग्राह्यः एवञ्च पदान्तस्य इति निषेधः विद्यते किल सः निषेधः वास्तविकपदान्तस्य अन्त्यस्य नकारस्य एव भवति इति न प्रथमस्यापि नकारस्य सः निषेधः भवत्येव तर्हि कुर्वन् इत्यत्र नत्वं न भवति कुर्वन् नास्ते इति दन्त्यनकारद्वयविशिष्टम् इष्टं रूपं सिद्ध्यत्येव इति तत्र समाहितम् यदागम इति न्यायेन आद्यस्यापि पदान्तग्रहणेन ग्रहणात् पदान्तस्य इति निषेधः इति अनया परिभाषया तर्हि अस्याः परिभाषायाः सञ्चारः कृतः त्वया किमुक्तं वर्णविषये एव इयं परिभाषा प्रवर्तते इत्युक्ते अत्र वर्णविषयः नास्ति
वर्णविषयः इत्युक्ते पदान्तशब्देन यदा अन्त्यः नकारः गृह्यते तदानीं पूर्वः अपि नकारः गृह्यते किल। एवञ्च तत् वर्णकार्यं नास्ति। नत्वं वर्णकार्यम् इति अन्यः विषयः। इदानीं पदान्तशब्देन अन्तिमनकारः यदा गृह्यते तदानीं पूर्वोऽपि ग्राह्यः इति अस्मिन् सन्दर्भे वर्णकार्यं किमपि नास्ति। तर्हि वर्णकार्ये एव इयं परिभाषा प्रवर्तते इत्युक्ते एतादृशसन्दर्भे अस्याः परिभाषायाः सञ्चारः तावत् असाधुः स्यात्। किञ्च तत्र भाष्यकारैः किं साधितम् इत्युक्ते आगमाः आगमिधर्मविशिष्टाः इति साधितं। सामान्यतया आगमी इत्युक्ते अवयवी उद्देश्यम् उच्यते। तत्र आगमिनः ये धर्माः सन्ति ते सर्वेपि धर्माः आगमानाम् अपि भवेयुः। आगमी प्रकृते कः नकारः, तस्मिन् कः धर्मः विद्यते, पदान्तत्वं विद्यते। तादृशपदान्तत्वं कस्यापि सम्भवति, अवयवीभूतस्य प्रथमनकारस्यापि सम्भवति इति साधितवान्। तत्सर्वम् असाधु स्यात् इत्यनया परिभाषया आगमानाम् आगमिधर्मवैशिष्ट्यम् अपि बोध्यते इति कस्य आशयः? भाष्यस्य आशयः। सः आशयः असङ्गतः स्यात् कदा? वर्णग्रहणे एव इयं परिभाषा प्रवर्तते अथवा अप्रवर्तते इत्यङ्गीकारे। इत्याशयिकगमुट्सूत्रस्थभाष्य असङ्गते एवम् एकः विषयः। किञ्च गुणादेः रपरत्वे रेफविशिष्टे गुणाद्येष्टव्यम्, अन्यथा ऋवर्णस्य गुणवृद्धि अरारावेव इति नियमोऽपि न स्यात्। तच्च वर्णग्रहणे एतद् अप्रवृत्तौ न सङ्गच्छते। तत्र सामान्यतया सर्वेषु अपि वर्णग्रहणेषु इयं परिभाषा न प्रवर्तते। किं कारणं? तत्र वर्णविषये एव अस्याः परिभाषायाः अनित्यत्वं साधितम्। अतः वर्णविषये सर्वत्र वर्णविषये अस्याः अनित्यत्वम् अवगम्यते वा? यत्र यत्र वर्णकार्यं क्रियते तत्र सर्वत्र इयं परिभाषा अनित्या एव। यदि सामान्यतया यदि अङ्गीकुर्मः तदानीं व्याकरणव्यवहारः कश्चन न सङ्गच्छते। कः व्यवहारः इत्युक्ते इदानीं पश्यन्तु, गुणः कस्य क्रियते इत्युक्ते अदेङ्गुणः इति केवलं ह्रस्वाकारस्य एव गुणः इति संज्ञा, एकारस्य ओकारस्य इति त्रयाणामेव। तर्हि गुणसंज्ञाकरणवेलायां केवलं ह्रस्व आकारः अस्ति, तस्य एव गुणः इति नाम। परन्तु सः अकारः, गुणसंज्ञकः अकारः यदा ऋकारस्य स्थाने प्रवर्तते तदानीम् अन्येन सूत्रेण उरन्रपरः इति सूत्रेण सः अर् इति एवं परिवृतः प्रवर्तते, अर् इति। तर्हि इदानीं यदा प्रकृते इदानीं जहार इति वृद्धिस्थलम् अस्माभिः दृष्टं, प्रणिधारयति इति दृष्टं। दृ इति ऋकारः धातुः, तस्य वृद्धिः, तस्य अचोञ्येणिति इति तस्य वृद्धिः क्रियते। तदानीं वृद्धिः इति वस्तुतः कस्य संज्ञा इत्युक्ते वृद्धिरादैच् इति आ ऐ औ इति त्रयाणां वृद्धिः इति संज्ञा। तर्हि आकारस्य एव वृद्धिः इति संज्ञा। अयम् एकः विषयः। आकारः यदा प्रवर्तते तदानीं सः रपरः प्रवर्तते इति अन्यत् सूत्रं। किं सूत्रम्? उरण्रपरः। उरण्रपरः इति सूत्रं तावत् यदा अण् ऋकारस्य स्थाने प्रवर्तते तदा सः रपरः सन् प्रवर्तते इति तावदेव उक्तं। सः अण् गुणसंज्ञकः यदा भवति, सः अण् वृत्तिसंज्ञकः यदा भवति तदा इति एवं रीत्या तत्सूत्रं न प्रतिपादयति। सः अकारः अण् गुणसंज्ञकः वा भवतु न वा भवतु, वृत्तिसंज्ञकः वा भवतु न वा भवतु, यदि अण् ऋकारस्य स्थाने प्रवर्तते तर्हि सः रपरः भवति, तावदेव। तर्हि प्रणिधारयति इत्यत्र ऋकारस्य स्थाने वृद्धिः विहिता। वृत्तिसंज्ञकाः एते त्रयः, एतेषु अन्यतमः आकारः। सः आकारः अण्, सः इदानीं ऋकारस्य स्थाने प्रवर्तमानः अस्ति। तदानीम् इदं सूत्रं तस्य रपरत्वं करोति। इदानीम् आर् इति भवति। इदानीम् आर् इत्यस्य वृत्तिसंज्ञा अस्ति वा न वा? प्रथमम् आ इत्यस्य वृत्तिसंज्ञा आसीत्, परन्तु रेफस्य आगमन अनन्तरम् आर् इति विद्यते किल, तस्य वृद्धिः इति संज्ञा अस्ति वा न वा?
एवम् अन्यत्र अर् इति विद्यते किल तस्य गुणः इति संज्ञा अस्ति वा न वा रेफविशिष्टस्य गुणः इति संज्ञा वृद्धिः इति संज्ञा वा अस्ति वा न वा इति प्रश्नः अस्ति इत्येव अस्माभिः स्वीकृतं गुणादेः रपरत्वे रेफविशिष्टे गुणाद्येष्टव्यं गुणत्वाद्येष्टव्यं तर्हि रेफविशिष्टः अर् गुणः रेफविशिष्टः आर् वृद्धिः इत्येव अस्माभिः अङ्गीकर्तव्यम् एवं यदि नाङ्गीक्रियते तर्हि एकं वाक्यं ऋवर्णस्य गुणवृद्धि अरारावेव इति ऋकारस्य स्थाने यः अर् सः गुणः एव ऋकारस्य स्थाने यः आर् सः वृद्धिः एव एवञ्च ऋकारस्य स्थाने यदा गुणः प्रवर्तते तदा अर् इत्येवं रूपः सः प्रवर्तते ऋकारस्य स्थाने यदा वृद्धिः प्रवर्तते तदा आ इत्येवं रूपः एव प्रवर्तते कः अभिप्रायः रेफविशिष्टस्य गुणः इति संज्ञा रेफविशिष्टस्य वृद्धिः इति संज्ञा इति अर्थः एतत् सर्वं कदा सङ्गच्छते इत्युक्ते यदागमपरिभाषया यदागमपरिभाषाम् आधारीकृत्य एव एतादृशव्यवहाराः अस्माकं शास्त्रे सङ्गच्छन्ति किं कारणं यदागमाः इति न्यायेन उरण्ड्रपरः इति सूत्रं स्वीकुर्वन्तु तत् सूत्रं किं वदति अण् रपरः भवति इति तत् सूत्रं वदति वर्णस्य स्थाने तत्र प्रवर्तमानः अण् तावत् रपरः भवति इत्युक्ते ऋकारस्य स्थाने यः प्रवर्तमानः यः अण् प्रवर्तते तस्य समीपे रेफः आगमः भवति इति तस्य सूत्रस्य अर्थः कस्य उरण्डपरः इति सूत्रस्य तर्हि अकारस्य स्थाने रेफः भवति परः इत्युक्ते तद् परत्र एव भवति आ इत्यस्य समीपे रेफः भवति आर् इति भवति एवञ्च रेफः आगमः इति वयं स्वीकुर्मः आगमिग्रहणेन एवञ्च अयं रेफः उद्देश्यस्य अवयवः अस्ति एवञ्च अवयविग्रहणेन आ इत्यस्य ग्रहणेन रेफोऽपि ग्राह्यः एवञ्च गुणशब्देन यदा आगृह्यते तदानीं रेफविशिष्टः अर् गुणः भवति वृद्धिशब्देन यदा आगृह्यते तदानीं रेफविशिष्टः आर् वृद्धिः भवति एवञ्च यदागमपरिभाषा वर्णविषये प्रवर्तते एव प्रवृत्तत्वादेव एतादृशव्यवहाराः किञ्च गुणादेः रपरत्वे अन्यथा ऋकारस्य गुणवृद्धि अरारावेव इति नियमः न स्यात् सः नियमः न तच्च वर्णग्रहणे एतदप्रवृत्तौ न सङ्गच्छते वर्णविषये वर्णग्रहणे एतदप्रवृत्तौ इत्युक्ते यदागमपरिभाषा न प्रवर्तते इत्युक्ते न सङ्गच्छते किं न सङ्गच्छते गुणादेः रपरत्वे रेफविशिष्टे गुणत्वाद्येष्टव्यम् इति कथनम् असङ्गतं स्यात् ऋवर्णस्य गुणवृद्धि अरारावेव इति कथनमपि असङ्गतं स्यात् अतः सामान्यतया सर्वेषु अपि वर्णविषयेषु इयं परिभाषा अनित्या इति कथनम् असाधु अत एव रदाभ्याम् इति सूत्रे भाष्यं गुणो भवति वृद्धिर्भवति इति रेफशिराः गुणवृद्धिसंज्ञकः अभिनिवर्तते तत्र प्रत्यक्षं प्रमाणं प्रदर्शयति भाष्यप्रमाणं भाष्यकारस्य वचनं कुत्र रदाभ्यां नो न समानपदे इत्यत्र गुणो भवति वृद्धिर्भवति कुत्रचित् गुणः भवति कुत्रचित् वृद्धिः भवति इत्यत्र उच्यते तत्र रेफविशिष्टः रेफशिराः इत्युक्ते रेफान्तः अर् इति अयं गुणः भवति आर् इति अयं वृद्धिः भवति इति सम्पूर्णः एव अर् इत्ययं गुणशब्देन स्वयं भाष्यकारैः निर्दिष्टः रेफशिराः गुणवृद्धिसंज्ञकः अभिनिवर्तते इति उक्तम् इति एतावता समापयामः श्रीगुरुभ्यो नमः।